ओम श्री हर हनुमते नमः। श्री आंजनेय स्तोत्रम। महेश्वर उवाच शृणु देवी प्रवक्ष्यामि स्तोत्रम सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमं। तृप्तकाञ्चन संकाशं नानारत्नविभूषितम् उद्यदालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिन संयुक्तं हेमयज्ञोपवीतिनं पिंगलाक्षं महाकायं टंकशैलेन्द्रधारिणं शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं। त्रिमूर्त्याकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहं। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम्। अचलज्योतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं। तृप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम्। अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनम्। अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहम्। त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभयकरं धृट्टङ्क नमाम्यहम्। सुरासुरगणे सर्वैः संस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमं। तृप्तकाञ्चन संकाशं नानारत्नविभूषितं उद्यदालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिन संयुक्तं हेमयज्ञोपवीतिनं पिंगलाक्षं महाकायं टंकशैलेन्द्रधारिणं शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं। त्रिमूर्त्याकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहम्। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम्। अचलज्योतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं। तृप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम्। अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनम्। अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहम्। त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं। मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभयकरं धृट्टङ्क नमाम्यहम्। सुरासुरगणे सर्वैः संस्तुतं प्रणमाम्यहम्। एवं ध्याये नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत् स्तोत्रमुत्तमं। तृप्तकाञ्चन संकाशं नानारत्नविभूषितं उद्यदालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिन संयुक्तं हेमयज्ञोपवीतिनं पिंगलाक्षं महाकायं
टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्याकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तम् आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम् अचलज्योतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तृप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभयकरं धृट्टङ्क नमाम्यहं सुरासुरगणे सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यायेन् नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। ईश्वरोवाच शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तृप्तकाञ्चनसङ्कासं नानारत्नविभूषितम् उद्यदालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्याकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम् अचलज्योतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तृप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभयकरं धृट्टङ्क नमाम्यहं सुरासुरगणे सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यायेन् नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। ईश्वरोवाच शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तृप्तकाञ्चनसङ्कासं नानारत्नविभूषितं उद्यदालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्याकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं
पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम् अचलज्योतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तृप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहम् त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभयकरं धृट्टङ्क नमाम्यहम् सुरासुरगणे सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यायेन् नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। ईश्वरोवाच शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमम् तृप्तकाञ्चन सङ्काशं नानारत्नविभूषितम् उद्यदालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्याकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहम् पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम् अचलज्योतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तृप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहम् त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभयकरं धृट्टङ्क नमाम्यहम् सुरासुरगणे सर्वैः संस्तुतं प्रणमाम्यहम् एवं ध्यायेन् नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। ईश्वरोवाच शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमम् तृप्तकाञ्चन सङ्काशं नानारत्नविभूषितम् उद्यदालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्याकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहम् पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम् अचलज्योतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तृप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनं
अतसी पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीता दुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं माला मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभयकरं धृट्टङ्क नमाम्यहं सुरासुरगणे सर्वः संस्तुतं प्रणमाम्यहम् एवं ध्याये नरो नित्यं सर्वपापः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। ईश्वरोवाच शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तृप्तकाञ्चन सङ्कासं नानारत्नविभूषितम् उद्यदालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्याकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहं अचलज्योतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तृप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीता दुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं माला मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभयकरं धृट्टङ्क नमाम्यहं सुरासुरगणे सर्वः संस्तुतं प्रणमाम्यहम् एवं ध्याये नरो नित्यं सर्वपापः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। ईश्वरोवाच शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तृप्तकाञ्चन सङ्कासं नानारत्नविभूषितं उद्यदालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्याकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम् अचलज्योतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तृप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीता दुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं माला मन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभयकरं
धृष्टङ्क नमाम्यहम् सुरासुरगणे सर्वः संस्तुतं प्रणमाम्यहम् एवं ध्यायेन् नरो नित्यं सर्वपापः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। ईश्वरुवाच शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तृप्तकाञ्चन संकाशं नानारत्नविभूषितं उद्यदालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्याकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम् अचलज्योतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तृप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभयकरं धृष्टङ्क नमाम्यहं सुरासुरगणे सर्वः संस्तुतं प्रणमाम्यहम् एवं ध्यायेन् नरो नित्यं सर्वपापः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। ईश्वरुवाच शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वभयापहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तृप्तकाञ्चन संकाशं नानारत्नविभूषितं उद्यदालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपिन संयुक्तं हेमयज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणं शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्याकमामस्तं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं आञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्य राक्षसान्तं नमाम्यहम् अचलज्योतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तृप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षराधिपं देवं हीरवर्णसमुज्ज्वलं नमामि जनतावन्ध्यं लङ्काप्रसादभञ्जनम् अतसी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणम् अंकुशं च दधानं च कपिवीरं नमाम्यहं त्रयोदशाक्षरयुतं सीतादुःखनिवारिणं पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशाङ्कुशाभयकरं धृष्टङ्क नमाम्यहं सुरासुरगणे सर्वः संस्तुतं प्रणमाम्यहम् एवं ध्यायेन् नरो नित्यं सर्वपापः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेव न संशयः। इति श्री आञ्जनेयस्तोत्रं श्री हनुमतार्पणमस्तु। ओम हनुमते नमः।